शरीरकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पृथिवी मे शरीरश्रुताः शरीरकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे ओषधि वनस्पतयो मे लोमसि श्रुताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे इन्द्रो मे बले श्रुतः बलगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पर्जन्यो मे मूर्धिस्रुतः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे आत्मा मात्मनिःसृतः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे ईशानः आत्मा मात्मनिःसृतः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पुनर्मा आत्मा पुनरायुरागात् पुनः प्राणः पुनरागोदमागात् वैश्वानरो विव्रावृदानः अन्तस्तिष्ठत्वमृतस्य गोदाः। ॐ निधनपदये नमः, निधनपदान्तिकाय नमः, ऊर्ध्वाय नमः, ऊर्ध्वलिङ्गाय नमः। शरीरकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पृथिवी मे शरीरश्रुताः शरीरकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्म।